ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीवगान्धी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। परिभाषेन्दुशेखरे अकृतव्यूहाः पाणिनीयाः इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। सेदुषः इति रूपविषये अनुपपत्तिः, अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः अर्थः, परिभाषायाः ज्ञापकत्वप्रदर्शनं, समर्थग्रहणेन अन्तरङ्गपरिभाषायाः अनित्यत्वनिराशः, परिभाषायाः प्रवृत्तौ निमित्तविनाशसम्भावनापि निमित्तम् इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः अपवादभूतायाः वारणादाङ्गं बलीयो भवति इति परिभाषायाः ज्ञापकत्वं, परिभाषा क्व प्रवर्तते तस्याः अनित्यत्वञ्च सप्रमाणं पूर्वस्मिन् पाठे निरूपितम्। अत्रापि अन्तरङ्गपरिभाषायाः अपवादभूतायाः अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः निरूपणं क्रियते। तत्र आदौ अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः अर्थविषये श्रीमतां दीक्षितानाम् आशयः कथमस्ति इति निरूप्यते। अत्र मूले पंक्तिः एवमस्ति। नन्वेवं सेदुष इत्यादौ अन्तरङ्गत्वात् इडागमे ततः सम्प्रसारणेपि इटः श्रवणापत्तिः इति। तत्र प्रथमतः इदानीं सेदिवान् इति रूपं कथं भवति इति विचारः क्रियते। सद् धातुः अस्ति। षद्ल विशरणगत्यवसादनेषु इति धातुः। तस्य धात्वादेशः इत्यनेन षकारस्य सकारे सति सद् इति भवति, लुकारस्य इत्संज्ञा भवति। अस्य कृत्प्रकरणे छन्दसि लिट् इत्यनेन छन्दसि लिड् विहितः। तदनन्तरं लिटः कानज्वा इत्यनेन लिट् स्थाने कानच् प्रत्ययः उक्तः। तदनन्तरं क्वसुश्च इति सूत्रेण लिट् स्थाने क्वसु प्रत्ययोपि उक्तः। एते प्रत्ययाः छन्दसि एव भवन्ति। तदनन्तरं भाषायां सदवसस्रुवः इति सूत्रमस्ति। तेन सूत्रेण भाषायामपि नाम लोकेपि सदधातोः वसधातोः सृधातोश्च लिट् भवति। लिटः स्थाने क्वसु प्रत्ययः कानच् एतौ द्वौ प्रत्ययौ भवतः इत्यर्थः। अतः प्रकृते सदधातोः लिट् भवति। लिट् स्थाने क्वसु प्रत्ययः। तथा सति इदानीं सद् क्वसु प्रत्यये उकारस्य इत्संज्ञा ककारस्य इत्संज्ञा वस् इति भवति। सद् वस् इति स्थिते इदानीम् अस्य कृदन्तत्वेन प्रातिपदिकसंज्ञा भवति। प्रथमतः सद् वस् इत्यवस्थायाम् अयञ्च वसु प्रत्ययः लिट् स्थाने कृतः खलु। अतः लिटः यानि कार्याणि तानि कार्याणि अत्रापि भवन्ति। अतः लिट् धातोरनभ्यासस्य इत्यनेन
धातोः द्वित्वं भवति। द्वित्वे सति सद् सद् वस् इति जाते अत एकहल् मध्ये अनादेशादेर्लिटि इत्यनेन लिन्निमित्तादेशादिकं न भवति यदङ्गं तदवयवस्य असंयुक्तहल् मध्यस्थस्य अकारस्य एकारस्यात् अभ्यासलोपश्च कितिलिटि इत्यर्थकेन अत्र कित् लिट् परकत्वम् अस्ति। असंयोगाल् लिट् कित् इत्यनेन असंयोगात् परः अपिलिट् कित् भवति इति कथनात् अयम् अपिलिट् भवति, अतः कित् भवति। कित्वात् अत्र इदानीं ये त्वम् अभ्यासलोपश्च भवतः। तथा चेत् सेद् वस् इति भवति। इदानीं वस्वेकाजात् घसाम् इति नियमात् आर्थातिकस्येड् बलादेः इत्यनेन वसुप्रत्ययस्य इडागमः भवति। इडागमे अस्ति सेद् इवस्, सेदिवस् मेलनेन सेदिवस् इति भवति। इदानीं सेदिवस् इत्यस्य कृदन्तत्वेन प्रातिपदिकसंज्ञायां सुप्रत्यये अनन्तरं वसु प्रत्ययः उगित् भवति। उगित्वात् उगितजां सर्वनामस्थाने अथातोः इत्यनेन नुमागमे उपधादीर्घे सुलोपे संयोगान्तलोपे सेदिवान् इति रूपं भवति। एतच्च रूपं प्रथमाविभक्तौ एकवचने भवति। एवमेव सेदिवान्, सेदिवांसौ, सेदिवांसः, सेदिवांसं, सेदिवांसौ, सेदुषः इति अस्माकं कृते इदानीं मूलग्रन्थे दत्तमस्ति। एतच्च रूपं शशि द्वितीया बहुवचने शशि भवति। अत्र अस्यापि प्रक्रिया किञ्चित् द्रष्टव्या। अत्रापि सद् वस् इत्यस्ति। सद् वस् इत्यवस्थायाम् इदानीं लिट् स्थानिकः क्वसु प्रत्ययः खलु, अतः धातोः द्वित्वे सति द्वित्वे अनन्तरम् अत एकहल् मध्ये अनादेशादेर्लिटि इत्यनेन ये त्वाभ्यासलोपो भवतः तदानीं सद् वस् इति जाते। इदानीं वसु प्रत्यय तदनन्तरं तस्मात् शस् प्रत्यये सति सेद् वस् शस् इति स्थिते इदानीं शस् प्रत्ययः अजादिः अस्ति, असर्वनामस्थानिकः प्रत्ययः अस्ति। अतः यचिभम् इत्यनेन यकारादिषु अजादिषु कप्रत्ययावधिषु स्वादिषु असर्वनामस्थानेषु परेषु पूर्वं भसंज्ञं स्यात् इत्यनेन भसंज्ञा अस्ति। भसंज्ञायाः सत्वात् वसोः सम्प्रसारणम् इत्यनेन वसुप्रत्यय घटक वकारस्य सम्प्रसारणं भवति। सम्प्रसारणं नाम इग्यणः सम्प्रसारणं। एण् स्थाने यः इग् भवति तस्य सम्प्रसारणम् इति संज्ञा शास्त्रे विहिता अस्ति। अतः वकारस्य हल्मात्रस्य सम्प्रसारणं भवति। तदानीं सद् उ अस् शस्, शस् नाम अस् इत्येव भवति। तदानीं सम्प्रसारणाच्च इत्यनेन सम्प्रसारणात् अचिपरे पूर्वरूपमेकादेशः स्यात् इति कथनात् अत्र पूर्वरूपे उकार अकारयोः स्थाने उकारे सति सद् वस्। इदानीं मेलने सदुस् इति भवति। सदुस् अस् इति जाते। इदानीं स्यासिवसिगसीनाञ्च इत्यनेन सकारस्य षत्वे सेदुष् अस् मेलने सेदुषस् ऋत्वे विसर्गे सेदुषः इति रूपं भवति। इदानीम् अनुपपत्तिः प्रदर्श्यते। सद् वस् इत्यवस्थायां सद् वस् शस् इति पदस्य विभज्यान्वाख्यानपक्षे अत्र शस् प्रत्ययं निमित्तीकृत्य भसंज्ञा अस्ति इति मत्वा वकारस्य सम्प्रसारणं वसोः सम्प्रसारणम् इत्यनेन सम्प्रसारणं प्राप्नोति। वस् प्रत्ययः आर्धधातुक इति मत्वा वस्वेकाजात् घसाम् इति नियमात् आर्धधातुकस्येड् बलादेः इत्यनेन इडागमः प्राप्नोति। इडागमः केवलं
वलादिः आर्धधातुकमस्ति चेत् इडागमः भवति। अतः इडागमः अत्र अन्तरङ्गः भवति। बहिर्भूत शस्निमित्तकत्वेन सम्प्रसारणं बहिरङ्गं भवति। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अत्र अन्तरङ्गत्वात् प्रथमतः इडागमः प्राप्नोति। इडागमे सति तदनन्तरम् इदानीं सेद् इवस् अस् इति भवति। तदनन्तरं वसोः सम्प्रसारणम् इत्यनेन सम्प्रसारणेपि इदानीं कृतः यः इडागमः अस्ति स च श्रूयेत। तथा चेत् सेदुषः इति रूपं न सिद्ध्यति। एवम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः स्वीकारे अत्र दोषः अस्ति इति दोषापादनं क्रियते। तदा इयं परिभाषा आरब्धा अकृतव्यूहाः पाणिनीयाः इति। पाणिनीयाः पाणिनिशिष्याः अकृतव्यूहाः भवन्ति इत्यर्थः। अत्र भाविनि निमित्तविनाशे इति अध्याहारः क्रियते। न कृतः अकृतः, विशिष्टः ऊहः व्यूहः। न कृतः अकृतः विशिष्टः ऊहः यैः ते अकृतव्यूहाः, अन्यपदार्थः पाणिनीयाः। अत्र भाविनि निमित्तविनाशे इत्यस्य अध्याहारः कृतः खलु। अतः भाविनि निमित्तविनाशे सति पाणिनीयाः तत्प्रयुक्तकार्य अभाववन्तः इति। अत्र व्यूहः इत्यस्य ऊहशब्दस्य व्यूह इत्यत्र वि इत्युपसर्गपूर्वक ऊहधातोः अत्र व्यूहः इति भवति। अत्र ऊह इत्यस्य निश्चय इत्यर्थः। एवञ्च भाविनि निमित्तविनाशे सति तत्प्रयुक्तकार्य अभावनिश्चयवन्तः भवति पाणिनीयाः पाणिनिशिष्याः इत्यर्थः स्वीक्रियते। प्रकृते अत्र किं जातम् इति चेत् सेदुषः इत्यत्र भाविनि सम्प्रसारणे सति इदानीम् इडागमस्य निमित्तं यदस्ति तन्निमित्तं सम्प्रसारणे सति नश्यति। अतः तत्प्रयुक्त इडागमः इदानीमेव पाणिनीयाः न कुर्वन्ति। तथा चेत् अत्र इडागमस्य प्रसक्तिः नास्ति। अतः सम्प्रसारणे सति सेदुषः इति शुद्धं रूपं सिद्ध्यति। अस्याः परिभाषायाः अर्थः एवं वर्णितः। प्रकृते अत्र परिशीलयामश्चेत् एतादृशः अर्थः अत्र फलति। बहिरङ्गेण अन्तरङ्गस्य निमित्तविनाशे पश्चात् सम्भाविते अन्तरङ्गन्न इति मूलपङ्क्तिः अस्ति। यदि बहिरङ्गशास्त्रेण अन्तरङ्गशास्त्रस्य निमित्तविनाशः भवति इति यदि चिन्तनम् अस्माकम् अस्ति चेत् तदानीं पूर्वं प्राप्नोति यत् कार्यम् अन्तरङ्गकार्यं तदपि कार्यं पाणिनीयाः न कुर्वन्ति। अतः प्रकृते अत्र भाविनि सम्प्रसारणेन वलादित्वस्य बहिरङ्गेण सम्प्रसारणेन अन्तरङ्गस्य इडागमस्य निमित्तविनाशः वलादित्वं नङ्क्ष्यति इति मत्वा तत्प्रयुक्तं कार्यम् इदानीमेव न कुर्मः। तथा चेत् अत्र इदानीम् इडागमस्य प्रसक्तिः नास्ति इति अनया परिभाषया तत्र इडागमः वारितः सेदुषः इति रूपमपि साधितम्। अस्याः परिभाषायाः ज्ञापकं किम् इति चेत् समर्थानां प्रथमाद्वा इति सूत्रस्थं समर्थानाम् इति पदम्। समर्थानां प्रथमाद्वा इति सूत्रस्य कः अर्थः इति किञ्चित् परिशीलयामः। समर्थानां प्रथमात् वा इति त्रीणि पदानि सन्ति। एतच्च सूत्रम् अधिकारसूत्रम् अस्ति। समर्थानां तद्धितेषु एतत् सूत्रं गच्छति।
अधिकाररूपेण गच्छति, गत्वा तथिताः समर्थेभ्यः भवन्ति। समर्थ इत्यस्य कः अर्थः इति चेत् सामर्थ्यञ्च अत्र कृतसन्धिकार्यत्वम् इति यावत् इति कौमुद्यां लिखितमस्ति। समर्थानां नाम कृतसन्धिकार्येभ्यः प्रथमात् इत्यस्य प्रथमोच्चारितबोध्यबोधकात् वा तथिताः भवन्ति इति सर्वेषु सूत्रेषु गत्वा बोधयन्ति। यथा उदाहरणतया तस्यापत्यम् इति सूत्रं स्वीकुर्मश्चेत् तत्र सूत्रे तस्य इति षष्ट्यन्तं पदं प्रथमोच्चारितमस्ति। अतः प्रथमोच्चारितात् षष्ट्यन्तात् अपत्यम् इत्यर्थे प्रत्ययाः भवन्ति वा भवन्ति इति सूत्रार्थः तत्र भवति। तेन उपगोः अपत्यम् इत्यत्र उपगु इति षष्ट्यन्तात् अनेन सूत्रेण तथितप्रत्ययः भवति, औपगवः इति रूपं सिद्ध्यति। तत्र सूत्रे समर्थग्रहणं किमर्थं कृतम् इति चेत् कृतसन्धिकार्येभ्यः तथितप्रत्ययाः भवेयुः इत्याशयेन तत्र समर्थग्रहणं कृतम्। इदानीं सूत्थितः इत्यादिस्थलेषु सु उत्थितः सूत्थितः इति, अत्र सूत्थितस्य अपत्यम् इत्यर्थे इदानीम् अत्र सौत्थितिः इति रूपं भवति। अतै इत्यनेन ई प्रत्ययः वक्तव्यः। सौत्थितिः इति सिद्धं रूपम् इष्टम्। सूत्थित इत्यवस्थायाम् इदानीं सवर्णदीर्घः कृतः, सवर्णदीर्घे अस्ति सूत्थित इति जातं। तदानीं सूत्थितस्य अपत्यम् इत्यर्थे षष्ट्यन्तात् सूत्थितशब्दात् इदानीम् ई प्रत्यये सति तथितेष्वचामादेः इत्यनेन आदिवृद्धौ सु इति ऊकारस्य औकारे सति सौत्थित ई इति जाते, यस्येति च इत्यनेन अकारस्य लोपे सति सौत्थिति इति तद्धितान्तं प्रातिपदिकं भवति। अतः सुप्रत्यये सति ऋत्वे विसर्गे सौत्थितिः इति रूपं भवति। अत्र एवम् इदानीं सु उत्थित सवर्णदीर्घः न कृतः इति चिन्तयामः। पदस्य विभज्यान्वाख्यानपक्षे सु उत्थित अनन्तरम् अण् प्रत्ययः अस्ति, ई प्रत्ययः अस्ति। ई प्रत्ययः अस्ति सु उत्थित ई इत्यवस्थायाम् इदानीं सु उ इत्यत्र सवर्णदीर्घः प्राप्नोति। अकस्सवर्णे दीर्घ इत्यनेन सवर्णदीर्घः प्राप्नोति। ई प्रत्ययं निमित्तीकृत्य सु इत्यत्र विद्यमानस्य उकारस्य तद्धितेष्वचामादेः इत्यनेन आदिवृद्धिः प्राप्नोति। तदानीं वृद्धिः बहिर्भूत तद्धितनिमित्तकत्वेन बहिरङ्गा भवति, सवर्णदीर्घः अन्तरङ्गः भवति। अतः अन्तरङ्गत्वात् सवर्णदीर्घे सूत्थित इति भवति। अतः तदानीं ततः परम् आदिवृद्धौ सौत्थितिः इति रूपं सिद्ध्यत्येव। तदानीम् अन्तरङ्ग असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषया अन्तरङ्गत्वात् पूर्वं सवर्णदीर्घे तदनन्तरं तद्धितेष्वचामादेः इत्यनेन आदिवृद्धौ सौत्थितिः इति रूपं भवत्येव। एवं रीत्या सौत्थितिः इति रूपं भवत्येव। एवं रीत्या सिद्धे अत्र सूत्रे समर्थानाम् इति सूत्रे समर्थग्रहणं व्यर्थम्। तद्व्यर्थीभूय एवं ज्ञापयति अकृतयोः पाणिनीयाः इति बोधयति। अकृतयोः पाणिनीयाः इति बोधयति। अतः अत्र भाविन्या आदिवृद्ध्या यदा सवर्णदीर्घः कृतः तदानीं भाविन्या आदिवृद्ध्या सवर्णाच्त्वविनाशः अस्ति। अतः इदानीं सवर्णदीर्घमेव न कुर्मः। अतः सवर्णदीर्घ एव
न प्रवर्तेत तथा न सवर्णदीर्घः अवश्यं भवतु इत्याशयेन समर्थानाम् इति सूत्रे समर्थग्रहणम्। अन्यथा किं भवति, यदा सवर्णदीर्घः अत्र न भवति तदानीं सु उत्थित इ इत्यवस्थायां सु इत्यत्र विद्यमान उकारस्य तद्धितेष्वचामादेः इत्यनेन आदिवृद्धौ सौ उत्थित इदानीम् आवादेशे साउत्थितिः इति रूपं प्राप्नोति। तादृशं रूपं मा भूत् इत्येतदर्थं समर्थानां प्रथमाद्वा इति सूत्रे समर्थग्रहणं कृतं। समर्थग्रहणकरणात् अत्र कृतसन्धिकार्येभ्य एव तद्धितोत्पत्तिः इति कथनात् अत्र प्रथमतः सवर्णदीर्घ एव भवति, तदनन्तरम् आदिवृद्धौ सौत्थितिः इति शुद्धं रूपं सिद्ध्यति, साधुरूपं सिद्ध्यति इति। अत्र पुनः शङ्का क्रियते, इदानीं भवता किमुक्तं, सवर्णदीर्घ अनन्तरं वृद्धिं कुर्मश्चेत् तदानीं सवर्णदीर्घनिमित्तस्य विनाशः जायते इत्युच्यते। परन्तु तदयुक्तं, कारणं यदा सवर्णदीर्घः कृतः तदानीमेव सवर्णदीर्घनिमित्तविनाशः नष्टः। अतः इदानीं वृद्ध्या सवर्णदीर्घनिमित्तविनाशः अत्र जातः इति वक्तुमेव न शक्यते। अतः अत्र परिभाषा विषये एव नास्ति इति चेत् तत्र समाधानमुच्यते। इदानीं सूत्थित इति ऊकारस्य यदा वृद्धिः क्रियते, तद्धितेष्वचामादेः इत्यनेन वृद्धिः क्रियते, तत्र ऊकारे उकारोऽपि अस्ति, उकारद्वयमस्ति। तत्र एकः उकारः निमित्तः भवति, अन्यः यतोहि एकादेशः खलु, एकादेशः उभयोः स्थाने कृतः। अतः तत्र ऊकारस्य नाशे सति तन्निमित्त सवर्णदीर्घनिमित्तविनाशोऽपि तत्र अस्त्येव। एकादेशस्थलेषु एवमेव सर्वत्र शास्त्रे व्यवहारः कर्तव्यः। अतः वृद्ध्या सवर्णदीर्घनिमित्तविनाशः अस्त्येव। अतः अत्र परिभाषायाः विषयः अस्ति इति ग्रन्थकर्तुः आशयः। इदानीं पुनः काचित् शङ्का क्रियते। अत्र तद्धितः बहिर्भूत वृद्धिः, बहिर्भूत तद्धितनिमित्तिका वृद्धिः। अतः अत्र सवर्णदीर्घः अन्तरङ्गः अस्ति। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अत्र व्यवहारः भवति वा इति शङ्का कृता। ततः पूर्वम् इदानीम् अत्र उच्यते, यद्यपि वृद्धिः कृता, वृद्धिः बहिर्भूत तद्धितनिमित्तिका अस्ति, सवर्णदीर्घः अन्तरङ्गः अस्ति। अतः अन्तरङ्गे बहिर्भूत तद्धितनिमित्तिका वृद्धिः अस्ति इत्युक्तं खलु। अन्तरङ्गः अस्ति सवर्णदीर्घः, अतः बहिर्भूत तद्धितनिमित्तिका वृद्धिः बहिरङ्गा भवति। अतः अन्तरङ्गपरिभाषया दीर्घस्य असिद्धत्वात् अत्र निमित्तविनाशः न जातः इति वक्तुं शक्यते। अतः कुतः परिभाषायाः अत्र अवसरः इति चेत् उच्यते, समर्थानां प्रथमाद्वा इति सूत्रे समर्थग्रहणेन एतद्विषये अकृतयोः पाणिनीयाः इति परिभाषा विषये असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा न प्रवर्तते इति कल्पना क्रियते। अतः अत्र असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः सञ्चारः न भवत्येव इति कल्पना क्रियते। अस्तु, इदानीम् एवमुच्यते, समर्थग्रहणेन, समर्थानां प्रथमाद्वा इति सूत्रस्थेन समर्थग्रहणेन अन्तरङ्गपरिभाषायाः
अनित्यत्वं वक्तुं शक्यते खलु। अन्तरङ्गपरिभाषायाः अनित्यत्वं वक्तुं शक्यते। यतः यदि अन्तरङ्गपरिभाषा अत्र प्रवर्तेत तदानीं समर्थग्रहणं व्यर्थम्। अतः समर्थग्रहणेन अन्तरङ्गपरिभाषायाः अनित्यत्वं ज्ञाप्यते। अनित्यत्वात् किं भवति? अत्र सवर्णदीर्घः न प्राप्नोति। सवर्णदीर्घस्य अप्राप्तौ तत्र सवर्णदीर्घसाधनार्थं सन्धिकार्यसाधनार्थम् अत्र सूत्रे समर्थग्रहणम् इति स्वांशचरितार्थं भवति। एवं रीत्या वक्तुं शक्यते खलु इति चेत् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः अत्र विषये एव नास्ति भोः। कारणम् अत्र अन्तरङ्गं कार्यमस्ति सवर्णदीर्घ, वृद्धिकार्यमस्ति बहिरङ्गं, वृद्धिकार्यं बहिरङ्गकार्यमस्ति। प्रथमतः इदानीं सवर्णदीर्घः अत्र जातः। असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः अर्थः अस्माभिः पूर्वं ज्ञात एव। कथमस्ति? जातस्य बहिरङ्गस्य समकालप्राप्तबहिरङ्गस्य च अन्तरङ्गे कर्तव्ये असिद्धत्वं बोधयति सा परिभाषा। प्रकृते अत्र अन्तरङ्गकार्यं जातं, जाते अन्तरङ्गे असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः प्रवृत्तिरेव वक्तुं न शक्यते। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः अत्र विषये एव नास्ति इति। इदानीं समर्थग्रहणेन अन्तरङ्गपरिभाषायाः अनित्यत्वं वक्तुं न शक्यते इति कुतः उक्तम् इति चेत् एषा एका परिभाषा स्वीकर्तव्या। इमां परिभाषां स्वीकुर्मश्चेत् अन्तरङ्गानपि विधीन् बहिरङ्गो लुग्बाधते, अन्तरङ्गानपि विधीन् बहिरङ्गो ल्यब्बाधते इति द्वयोः परिभाषयोः अकृतयोः पाणिनीयाः इति परिभाषायामेव अन्तर्भावः भवति। अतः एतादृशं लाघवमप्यस्ति, परिभाषाद्वयकल्पनाप्रयुक्तगौरवमपि नास्ति। केवलम् इमाम् अकृतयोः पाणिनीयाः इति परिभाषां स्वीकुर्मश्चेत् अतः लाघवादपि एषा परिभाषा स्वीकर्तव्या इति। तदनन्तरं कश्चित् विशिष्टः अंशः अपि अत्र इदानीं प्रतिपाद्यते। अस्याः परिभाषायाः प्रवृत्तौ निमित्तविनाशसम्भावनापि निमित्तं, निमित्तविनाशसम्भावना यत्र भवति तत्र एषा परिभाषा प्रवर्तते। अत्र अपि न पूर्वोक्तस्थले अपि प्रवर्तते। यत्र संभावना नास्ति तत्रापि प्रवर्तते, यत्र संभावना भवति तादृशेषु स्थलेष्वपि एषा परिभाषा प्रवर्तते। अतएव गोमद्दण्डी इत्यत्र हल्यादिलोपो न इति मूलकारस्य पंक्तिः अस्ति। गोमांश्चासौ दण्डी च इति कर्मधारयसमासः। गोमतु सु दण्डीसु इति अलौकिकविग्रहवाक्यं भवति। तदानीं सुपोः समासे विद्यमानयोः सुपोः सुपोधातुप्रातिपदिकयोः इच्छनेन लुक् भवति। लुक् अनन्तरं गोमतु दण्डिन् इति जाते अनन्तरं विशिष्टात् सुप्रत्यये स्वादिकार्याणि भवन्ति, गोमद्दण्डी इति रूपं भवति। अत्र गोमतु सु दण्डिन्सु इत्यवस्थायां हल्याभ्यो दीर्घास्तुतिस्य पृक्तं हलु इत्यनेन सुलोपः उभयत्रापि प्राप्नोति। सुपोधातुप्रातिपदिकयोः इत्यनेन लुक् प्राप्नोति। तदा हल्यादिलोपकाले सामासिकलुकः प्राप्तिः नास्ति। यतोहि सामासिकलुकः प्राप्तिः कदा हल्यादिलोपः हलन्तात्परत्वेन अपृक्तसु अस्ति चेत् भवति। गोमतु सु इत्यत्र हलन्तात्परत्वेन अपृक्तसु अस्ति,
दण्डिन्सु इत्यत्रापि हलन्तात् परत्वेन अपृक्त सुप्रत्ययः अस्ति। अतः उभयत्रापि हल्याभ्यो दीर्घास् इति स्वपृक्तं हल् इत्यनेन सुलोपस्य प्राप्तिः अस्ति। समासलुक् वक्तव्यमिति चेत् अत्र पदद्वय संबंधी समासाश्रित समास अपेक्षा अस्ति। अतः यदा हल्यादिलोपः प्राप्नोति तदानीं सामासिकलुकः प्राप्तिः नास्ति। अप्राप्य तदुत्तरञ्च अपहार्याभावात्, तदुत्तरं हल्यादिलोप अनन्तरम् अपहार्याभावात् अप्राप्य लोपस्यैव आपत्तेः। अतः अत्रापि एतादृशी संभावना अस्ति। यदि लोपो न स्यात् तर्हि लुक् स्यात् इति संभावना अस्ति। अतः संभावनायामपि अस्याः प्रवृत्तिस्वीकारात् अत्र हल्यादिलोपः न भवति। यदि हल्यादिलोपः भवति चेत् तदानीं गोमत् इत्यत्र प्रत्ययलक्षणेन यदि लोपश्चेत् तदानीं प्रत्ययलक्षणेन अत्र उगितचां सर्वनामस्थाने अधातोः इत्यनेन नुमागमः स्यात्। तथा चेत् गोमद्दण्डी इति रूपं न सिद्ध्येत्। अतः अस्याः परिभाषायाः प्रवृत्तौ निमित्तविनाश संभावनापि निमित्तम्। अत एव गोमद्दण्डी इत्यत्र नुमादयः न भवन्ति हल्यादिलोप अकरणात्। तर्हि एवं रीत्या निमित्तविनाश संभावनापि अस्याः परिभाषायाः प्रवृत्तौ निमित्तम् इति भवता स्वीक्रियते चेत् अल्लोपोनः इति सूत्रस्थं तप्रकरणं व्यर्थं भवति। अल्लोपोनः इति सूत्रेण अंगावयव असर्वनामस्थान यजादिपरो यजादिस्वादिपरो यो अन् तस्य अकारस्य लोपस्यात् इति लोपः विधीयते। राज्ञः इत्यादीनि उदाहरणानि भवन्ति, तद् भवन्तः सर्वे जानन्त्येव। अत् लोपः अनः इति अत् इति तपरकरणं कृतं। तपरकरणस्य किं प्रयोजनम् इति चेत् दीर्घ अनः लोपव्यावृत्त्यर्थम्। आनः इत्यत्र लोपवारणाय कृतम्। आनः इति रूपं कथं भवति इति किञ्चित् परिशीलनीयम्। अनप्राणने इति धातुः अस्ति, आदादिकः अस्ति। तस्य क्विप्रत्यये अन् क्विप्, क्विप् सर्वलोपि प्रत्ययः, अतः तत्र किमपि न भवति। अन् इति स्थिते इदानीम् अनुनासिकस्य क्विजलो क्ञिति इत्यनेन अनुनासिकान्तस्य उपधायाः दीर्घस्यात् क्वौ जलादौ क्ञिति इति अत्र उपधादीर्घः भवति। उपधादीर्घे सति आन् इति भवति। तस्य द्वितीया विभक्ति बहुवचने शस् प्रत्यये आन् अस्, आन् शस् इति स्थिते इदानीम् अत्र विद्यमानस्य आकारस्य लोपवारणार्थम् अत्र तप्रकरणं कृतं। तप्रकरणात् इदानीम् अत्र विद्यमानस्य आकारस्य लोपः न भवति। आनः, आन् अस्, आनस् ऋत्वे विसर्गे आनः इति रूपं सिद्ध्यति। तर्हि अत्रापि यदि दीर्घ स्यात् तदानीं यदि लोपः स्यात् तद् दीर्घो न स्यात् इति संभावनया दीर्घ अप्रवृत्तौ तप्रकरणं व्यर्थं खलु इति चेत् तच्च तप्रकरणं व्यर्थीभूय अस्याः परिभाषायाः अनित्यत्वं ज्ञापयति। अनित्यत्वात् किं भवति? अत्र इदानीं दीर्घः वारयितुं न शक्यते, अनया परिभाषया वारयितुं न शक्यते। तथा चेत् दीर्घः भवति। दीर्घे सति इदानीम् अत्र तप्रकरणं नास्ति चेत् लोपः प्राप्नोति। तल्लोपवारणार्थम् अत्र तप्रकरणं स्वांसे चरितार्थम्। अनित्यत्वे फलम् अतिभवकान् इति रूपसिद्धिः प्रयोजनम्। भवकन्तम् अतिक्रान्तः अतिभवकान् इति रूपं भवति। अत्र भवच्छब्दः
सर्वादिगणे पठितः। अतः तस्य अव्ययसर्वनाम्नाम् अकच् प्राक् टेः इत्यनेन टेः प्राक् अकच् प्रत्यये सति भवकद् इति भवति, भवत् इति शब्दः भवकद् इति भवति। इदानीं भवकन्तम् अतिक्रान्तः इत्यर्थे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यनेन समासः कृतः। समासे सति इदानीं वस्तुतः भवच्छब्दः उपसर्जनं, भवच्छब्दः उपसर्जनः अस्ति। उपसर्जनत्वात् संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति सर्वादीनां सर्वादिगणपठितानां संज्ञानाम् उपसर्जनानां सर्वनामसंज्ञा नास्ति। अतः इदानीं वस्तुतः अस्य उपसर्जनत्वात् सर्वनामसंज्ञायाः अभावात् अकच् न स्यात्। परं यदा भवच्छब्दः केवलं भवच्छब्दः आसीत् तदानीं भवच्छब्दः अनुपसर्जनः अस्ति। अनुपसर्जनत्वात् तत्र अकच् प्रत्ययः प्रवृत्तः। इदानीम् उपसर्जनत्वेपि स च अकच् प्रत्ययः अत्र न गतः। यदि अतः अतिभवकान् इति रूपं सिद्ध्यति। यदि एषा परिभाषा नित्या स्यात् तदानीं भाविनिकाले भवच्छब्दस्य अत्यादयः क्रान्ताद्यर्थे इत्यनेन समासे सति उपसर्जनत्वं नङ्क्षति इति पर्यालोच्य इदानीमेव अत्र अकचं न कुर्मश्चेत् तदानीम् अतिभवकान् इति रूपं न सिद्ध्यति। अतः अस्याः परिभाषायाः अनित्यत्वस्वीकारात् भाविनिकाले अस्य अनुपसर्जनत्वस्य नाशेपि सम्प्रति अनुपसर्जनत्वम् अस्ति इति मत्वा अकच् प्रत्ययः प्रवर्तते। स च अकच् प्रत्ययः अनन्तरं भवच्छब्दस्य उपसर्जनत्वेपि समासे श्रूयते। अतः अतिभवकान् इति रूपसिद्धिः अस्याः परिभाषायाः अनित्यत्वे प्रमाणं भवति। एवञ्च एषा परिभाषा शास्त्रे स्वीकृता, परन्तु अनित्यत्वात् क्वचिल्लक्ष्ये न प्रवर्तते इति शास्त्रकाराणां निर्णयः। एतत् सर्वं श्रीमतां दीक्षितानां मतानुसारेण